श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। ये नमः श्रीहरये नमः श्रीहरये नमः। जय जय राम राम। दशमः सर्गः। मन्दोदरी दर्शनम्। तत्र दिव्योपमं मुख्यं स्फाटिकं रत्नभूषितं। तत्र दिव्योपमं मुख्यं स्फाटिकं रत्नभूषितं। अवेक्षमाणो हनुमान् ददर्श शयनासनम्। अवेक्षमाणो हनुमान् ददर्श शयनासनम्। तत्र दिव्योपमं मुख्यं स्फाटिकं रत्नभूषितम्। अवेक्षमाणो हनुमान् ददर्श शयनासनम्। दान्तकाञ्चन चित्राङ्गैः वैडूर्यैश्च वरासनैः। दान्तकाञ्चन चित्राङ्गैः वैडूर्यैश्च वरासनैः। महार्हास्तरणोपेतैः उपपन्नं महाधनैः। महार्हास्तरणोपेतैः उपपन्नं महाधनैः। दान्तकाञ्चन चित्राङ्गैः वैडूर्यैश्च वरासनैः। महार्हास्तरणोपेतैः उपपन्नं महाधनैः। तस्य चैकतमे देशे सोऽग्र्यमाला विभूषितम्। तस्य चैकतमे देशे सोऽग्र्यमाला विभूषितम्। ददर्श पाण्डरं छत्रम् ताराधिपतिसन्निभम्। ददर्श पाण्डरं छत्रम् ताराधिपतिसन्निभम्। तस्य चैकतमे देशे सोऽग्र्यमाला विभूषितम्। ददर्श पाण्डरं छत्रम् ताराधिपतिसन्निभम्। जातरूपपरिक्षिप्तम् चित्रभानुसमप्रभम्। जातरूपपरिक्षिप्तम् चित्रभानुसमप्रभम्। अशोकमाला विततम् ददर्श परमासनम्। अशोकमाला विततम् ददर्श परमासनम्। जातरूपपरिक्षिप्तम् चित्रभानुसमप्रभम्। अशोकमाला विततम् ददर्श परमासनम्। वालव्यजनहस्ताभिः वीज्यमानं समन्ततः।
बालव्यजनहस्ताभिः बालव्यजनहस्ताभिः वीज्यमानं समन्ततः बीजमानं समन्ततः गन्धैश्च विविधैर्जुष्टम् गन्धैश्च विविधैर्जुष्टम् वरधूपेन धूपितम् वरधूपेन धूपितम् गन्धैश्च विविधैर्जुष्टम् गन्धैश्च विविधैर्जुष्टम् वरधूपेन धूपितम् वरधूपेन धूपितम् बालव्यजनहस्ताभिः बीजमानं समन्ततः गन्धैश्च विविधैर्जुष्टम् वरधूपेन धूपितम् परमास्तरणास्तीर्णम् परमासरणासीर्णम् आविकाजिनसंवृतम् आविकाजिनसंवृतम् परमास्तरणास्तीर्णम् परमासरणासीर्णम् आविकाजिनसंवृतम् आविकाजिनसंवृतम् दामभेर्वरमाल्यानाम् कामधेर्वरमाल्यानाम् समन्तादुपशोभितम् समन्तादुपशोभितम् दामभेर्वरमाल्यानाम् कामधेर्वरमाल्यानाम् समन्तादुपशोभितम् समन्तादुपशोभितम् परमासरणासीर्णम् आविकाजिनसंवृतम् कामधेर्वरमाल्यानाम् समन्तादुपशोभितम् तस्मिन् जीमूतसङ्काशम् तस्मिन् जीमूतसङ्काशम् प्रदीप्तोत्तमकुण्डलम् प्रदीप्तोत्तमकुण्डलम् तस्मिन् जीमूतसङ्काशम् तस्मिन् जीमूतसङ्काशम् प्रदीप्तोत्तमकुण्डलम् प्रदीप्तोत्तमकुण्डलम् लोहिताक्षम् महाबाहुम् लोहिताक्षम् महाबाहुम् महारजतवाससम् महारजतवाससम् लोहिताक्षम् महाबाहुम् लोहिताक्षम् महाबाहुम् महारजतवाससम् महारजतवाससम् तस्मिन् जीमूतसङ्काशम् प्रदीप्तोत्तमकुण्डलम् लोहिताक्षम् महाबाहुम् महारजतवाससम् लोहितेनानुलिप्ताङ्गम् लोहितेनानुलिप्ताङ्गम् चन्दनेन सुगन्धिना चन्दनेन सुगन्धिना लोहितेनानुलिप्ताङ्गम् लोहितेनानुलिप्ताङ्गम् चन्दनेन सुगन्धिना चन्दनेन सुगन्धिना सन्ध्यारक्तमिवाकाशे सन्ध्यारक्तमिवाकाशे तोयदं सतडिद्गणम् तोयदम् सतडिद्गणम् सन्ध्यारक्तमिवाकाशे सन्ध्यारक्तमिवाकाशे तोयदं सतडिद्गणम् तोयदम् सतडिद्गणम् लोहितेनानुलिप्ताङ्गम् चन्दनेन सुगन्धिना सन्ध्यारक्तमिवाकाशे तोयदम् सतडिद्गणम् वृतमाभरणैर्दिव्यैः वृतमाभरणैर्दिव्यैः सुरूपं कामरूपिणम् सुरूपम् कामरूपिणम् वृतमाभरणैर्दिव्यैः वृतमाभरणैर्दिव्यैः सुरूपं कामरूपिणम् सुरूपम् कामरूपिणम् सवृक्षवनगुल्माढ्यम् सवृक्षवनगुल्माढ्यम् प्रसुप्तमिव मन्दरम् प्रसुप्तमिव मन्दरम् सवृक्षवनगुल्माढ्यम् सवृक्षवनगुल्माढ्यम् प्रसुप्तमिव मन्दरम् प्रसुप्तमिव मन्दरम् वृतमाभरणैर्दिव्यैः सुरूपम् कामरूपिणम् सवृक्षवनगुल्माढ्यम् प्रसुप्तमिव मन्दरम् क्रीडित्वोपरतं रात्रौ क्रीडितोपरतम् रात्रौ वराभरणभूषितम् वराभरणभूषितम् क्रीडित्वोपरतं रात्रौ क्रीडितोपरतम् रात्रौ वराभरणभूषितम् वराभरणभूषितम् प्रियं राक्षसकन्यानां प्रियम् राक्षसकन्यानाम् राक्षसानां सुखावहम् राक्षसानाम् सुखावहम् प्रियं राक्षसकन्यानां प्रियम् राक्षसकन्यानाम् राक्षसानां सुखावहम् राक्षसानाम् सुखावहम् क्रीडितोपरतम् रात्रौ वराभरणभूषितम् प्रियम् राक्षसकन्यानाम् राक्षसानाम् सुखावहम्
क्रीत्वाप्युपरतं चापि ददर्श स महाकपिः क्रीत्वाप्युपरतं चापि ददर्श स महाकपिः भास्वरे शयने वीरं प्रसुप्तं राक्षसाधिपम् भास्वरे शयने वीरं प्रसुप्तं राक्षसाधिपम् पीत्वाप्युपरतं चापि ददर्श स महाकपिः भास्वरे शयने वीरं प्रसुप्तं राक्षसाधिपम् निःश्वसन्तं यथा नागम् रावणं वानरर्षभः निःश्वसन्तं यथा नागम् रावणं वानरर्षभः आसाद्य परमोद्विग्नः सोपासर्पत्सुभीतवत् आसाद्य परमोद्विग्नः सोपासर्पत्सुभीतवत् निःश्वसन्तं यथा नागं रावणं वानरर्षभः आसाद्य परमोद्विग्नः सोपासर्पत्सुभीतवत् अथारोहणमासाद्य वेदिकान्तरमाश्रितः अथारोहणमासाद्य वेदिकान्तरमाश्रितः क्षीभं राक्षसशार्दूलम् प्रेक्षते स्म महाकपिः क्षीभं राक्षसशार्दूलम् प्रेक्षते स्म महाकपिः अथारोहणमासाद्य वेदिकान्तरमाश्रितः क्षीभं राक्षसशार्दूलम् प्रेक्षते स्म महाकपिः शुशुभे राक्षसेन्द्रस्य स्वपतः शयनोत्तमम् शुशुभे राक्षसेन्द्रस्य स्वपतः शयनोत्तमम् गन्धहस्तिनि संविष्टे यथा प्रस्रवणं महत् गन्धहस्तिनि संविष्टे यथा प्रस्रवणं महत् शुशुभे राक्षसेन्द्रस्य स्वपतः शयनोत्तमम् गन्धहस्तिनि संविष्टे यथा प्रस्रवणं महत् काञ्चनाङ्गदनद्धौ च ददर्श स महात्मनः काञ्चनाङ्गदनद्धौ च ददर्श स महात्मनः विक्षिप्तौ राक्षसेन्द्रस्य भुजाविन्द्रध्वजोपमौ विक्षिप्तौ राक्षसेन्द्रस्य भुजाविन्द्रध्वजोपमौ काञ्चनाङ्गदनद्धौ च ददर्श स महात्मनः विक्षिप्तौ राक्षसेन्द्रस्य भुजाविन्द्रध्वजोपमौ ऐरावतविषाणाग्रैः आपीडनकृतव्रणौ ऐरावतविषाणाग्रैः आपीडनकृतव्रणौ वज्रो लिखितपीनांसौ विष्णुचक्रपरीक्षतौ वज्रो लिखितपीनांसौ विष्णुचक्रपरीक्षतौ ऐरावतविषाणाग्रैः आपीडनकृतव्रणौ
समसुजातांसौ पीनौ समसुजातांसौ संगतौ बलसंयुतौ संगतौ बलसंयुतौ पीनौ समसुजातांसौ पीनौ समसुजातांसौ संगतौ बलसंयुतौ संगतौ बलसंयुतौ सुलक्षणनखाङ्गुष्टौ सुलक्षणनखाङ्गुष्टौ स्वङ्गुलीयकलक्षितौ स्वङ्गुलीयकलक्षितौ सुलक्षणनखाङ्गुष्टौ सुलक्षणनखाङ्गुष्टौ स्वङ्गुलीयकलक्षितौ स्वङ्गुलीयकलक्षितौ पीनौ समसुजातांसौ संगतौ बलसंयुतौ सुलक्षणनखाङ्गुष्टौ स्वङ्गुलीयकलक्षितौ संहतौ परिघाकारौ संहतौ परिघाकारौ वृत्तौ करिकरोपमौ वृत्तौ करिकरोपमौ संहतौ परिघाकारौ संहतौ परिघाकारौ वृत्तौ करिकरोपमौ वृत्तौ करिकरोपमौ विक्षिप्तौ शयने शुभ्रे विक्षिप्तौ शयने शुभ्रे पञ्चशीर्षा विवोरगौ पञ्चशीर्षा विवोरगौ विक्षिप्तौ शयने शुभ्रे विक्षिप्तौ शयने शुभ्रे पञ्चशीर्षा विवोरगौ पञ्चशीर्षा विवोरगौ संहतौ परिघाकारौ वृत्तौ करिकरोपमौ विक्षिप्तौ शयने शुभ्रे पञ्चशीर्षा विवोरगौ शशक्षतजकल्पेन शशक्षतजकल्पेन सुशीतेन सुगन्धिना सुशीतेन सुगन्धिना शशक्षतजकल्पेन शशक्षतजकल्पेन सुशीतेन सुगन्धिना सुशीतेन सुगन्धिना चन्दनेन पराध्येन चन्दनेन पराध्येन स्वनुलिप्तौ स्वलङ्कृतौ स्वनुलिप्तौ स्वलङ्कृतौ चन्दनेन पराध्येन चन्दनेन पराध्येन स्वनुलिप्तौ स्वलङ्कृतौ स्वनुलिप्तौ स्वलङ्कृतौ शशक्षतजकल्पेन सुशीतेन सुगन्धिना चन्दनेन पराध्येन स्वनुलिप्तौ स्वलङ्कृतौ उत्तमस्त्री विमृदितौ उत्तमश्री विमृदितौ गन्धोत्तमनिषेवितौ गन्धोत्तमनिषेवितौ उत्तमस्त्री विमृदितौ उत्तमश्री विमृदितौ गन्धोत्तमनिषेवितौ गन्धोत्तमनिषेवितौ यक्षपन्नगगन्धर्व यक्षपन्नगगन्धर्व देवदानवराविणौ देवदानवराविणौ यक्षपन्नगगन्धर्व यक्षपन्नगगन्धर्व देवदानवराविणौ देवदानवराविणौ उत्तमश्री विमृदितौ गन्धोत्तमनिषेवितौ यक्षपन्नगगन्धर्व देवदानवराविणौ ददर्श स कपिस्तस्य ददर्श स कपिस्तस्य बाहू शयन संस्थितौ बाहू शयन संस्थितौ ददर्श स कपिस्तस्य ददर्श स कपिस्तस्य बाहू शयन संस्थितौ बाहू शयन संस्थितौ मन्दरस्यान्तरे सुप्तौ मन्दरस्यान्तरे सुप्तौ महाहीरुषिताविव महाहीरुषिताविव मन्दरस्यान्तरे सुप्तौ मन्दरस्यान्तरे सुप्तौ महाहीरुषिताविव महाहीरुषिताविव ददर्श स कपिस्तस्य बाहू शयन संस्थितौ मन्दरस्यान्तरे सुप्तौ महाहीरुषिताविव ताभ्यां स परिपूर्णाभ्यां ताभ्यां स परिपूर्णाभ्यां भुजाभ्यां राक्षसेश्वरः भुजाभ्यां राक्षसेश्वरः ताभ्यां स परिपूर्णाभ्यां ताभ्यां स परिपूर्णाभ्यां भुजाभ्यां राक्षसेश्वरः भुजाभ्यां राक्षसेश्वरः शुशुभे चलसङ्काशः शुशुभे चलसङ्काशः शृङ्गाभ्यामिव मन्दरः शृङ्गाभ्यामिव मन्दरः शुशुभे चलसङ्काशः शुशुभे चलसङ्काशः शृङ्गाभ्यामिव मन्दरः शृङ्गाभ्यामिव मन्दरः ताभ्यां स परिपूर्णाभ्यां भुजाभ्यां राक्षसेश्वरः शुशुभे चलसङ्काशः शृङ्गाभ्यामिव मन्दरः
चूतपुन्नागसुरभिः चूतपुन्नागसुरभिः बकुलोत्तमसंयुतः बकुलोत्तमसंयुतः चूतपुन्नागसुरभिः चूतपुन्नागसुरभिः बकुलोत्तमसंयुतः बकुलोत्तमसंयुतः मृष्टानरससंयुक्तः मृष्टानरससंयुक्तः पानगन्धपुरःसरः पानगन्धपुरःसरः मृष्टानरससंयुक्तः मृष्टानरससंयुक्तः पानगन्धपुरःसरः पानगन्धपुरःसरः चूतपुन्नागसुरभिः बकुलोत्तमसंयुतः मृष्टानरससंयुक्तः पानगन्धपुरःसरः तस्य राक्षससिंहस्य निश्चक्राममहामुखात् तस्य राक्षससिंहस्य निश्चक्राममहामुखात् शयानस्य विनिश्वासः पूरयन्निव तद्गृहम् शयानस्य विनिश्वासः पूरयन्निव तद्गृहम् तस्य राक्षससिंहस्य निश्चक्राममहामुखात् शयानस्य विनिश्वासः पूरयन्निव तद्गृहम् मुक्तामणिविचित्रेण काञ्चनेन विराजितम् मुक्तामणिविचित्रेण काञ्चनेन विराजितम् मुकुटेनापवृत्तेन कुण्डलोज्ज्वलिताननम् मुकुटेनापवृत्तेन कुण्डलोज्ज्वलिताननम् मुक्तामणिविचित्रेण काञ्चनेन विराजितम् मुकुटेनापवृत्तेन कुण्डलोज्ज्वलिताननम्